चिदम्बरेश्वरशम्भुः नटेशो नटनप्रियः सो नृतराजः सभापतिः पुण्डरीकपुराधीशः श्रीमद्देमसभेश्वरः शिवश्चिदम्बरमनुर्मन्त्र मूर्तिहरिप्रियः द्वादशान्तस्थितो नृत्तो नृत्तमूर्तिपरात् परः परानन्दः परं ज्योतिः आनन्दो विभुदेश्वरः परप्रकाशो नृत्ताङ्गो नृत्तपादस्त्रिलोचनः व्याघ्रपादप्रियो मन्त्र राजस्त्रीवनेश्वरः हरोरत्नसभानादः पतञ्जलिवरप्रदः मन्त्रविग्रह ओङ्कारः शङ्करचन्द्रशेखरः नीलकण्ठो ललाटाक्षो वह्निहस्तो महेश्वरः आनन्दताण्डवः श्वेतो गङ्गाधरो जटाधरः चक्रेशः कुञ्चितपदः भयप्रदः मणिनूपुरपादाव्यः त्रिपुरावल्लभेश्वरः बीजहस्तः चक्रनाथो बिन्दुत्रैकोणवासकः पाञ्चभौतिकदेहाङ्गः परमानन्दताण्डवः भुजङ्गभूषणः पञ्चदशाक्षरमनो हरः विश्वेश्वरो विरूपाक्षो विश्वातीतो जगद्गुरुः त्रिचत्वारिंशत् प्रभाचक्रेश्वरप्रभुः नवावरणचक्रेशो नवचक्रेश्वरी प्रियः नाट्येश्वरसभानादः सिंहवर्म प्रपूजितः व्याघ्रचन्माम्बरधरो भीमः क्रीङ्कारनायकः किङ्काररुद्रश्रीशिवस्तत्त्वातीतो निरञ्जनः रामोऽनन्तस्तत्त्वमूर्तिः रुद्रकालान्तको व्ययःकारशम्भुरव्यक्तः त्रिगुणश्चित्प्रकाशकः सौङ्कारसोमस्तत्त्वज्ञो घोरो दक्षाध्वरान्तकः कामारिर्गजसंहर्ता वीरभद्रसदाशिवः ಭಿಟನ ಕೃಷ್ಣಗಂಧ ಪ್ರಿಯಲಭೈರವ ನೃಸಿಂಹರ್ಭಹರಣೋ ಭದ್ರಕಾಂತಕ ನಿರ್ವಿಕಲ್ಪೋ ನಿರಾಕಾರೋ ನಿರ್ಮಲಾಂಗೋ ನಿರಾಮ ब्रह्मविष्णुप्रियः आनन्दनटेषु भक्तवत्सलः श्रीमद्भ्रसभानाथः शिवकामीमनोहरः श्रीमदानन्दनटराजस्याष्टोत्तरं शतं नाम्नां सङ्कीर्तयेत् नित्यं सर्वपापप्रणशकं पुत्रपौत्रप्रदं वंशवृद्धिदं विशनाशनम् आयुष्करं याधिहरं सर्वसम्पत्प्रदायकं सर्वमङ्गलसम्प्राप्तिः जायेतस्य हि चिदम्बरेश्वरशम्भुः नटेशो नटनप्रियः अपस्मारहरोहंसो नृतराजः सभापतिः पुण्डरीकपुराधीशः श्रीमद्देमसभेश्वरः शिवचिदम्बरमनुर्मन्त्र मूर्तिहरिप्रियः द्वादशान्तस्थितो नृत्तो नृत्तमूर्तिपरात् परः परानन्दः परं ज्योतिः आनन्दो विभुदेश्वरः परप्रकाशो नृत्ताङ्गो नृत्तपादस्त्रिलोचनः व्याघ्रपादप्रियो मन्त्र राजस्त्रीवनेश्वरः हरो रत्नसभानाधः पतञ्जलिवरप्रदः मन्त्रविग्रहवोङ्कारः शङ्करचन्द्रशेखरः नीलकण्ठो ललाटाक्षो वह्निहस्तो महेश्वरः आनन्दताण्डवः स्वेतो गङ्गाधरो जटाधरः चक्रेशः कुञ्चितपदः श्रीचक्राङ्गोभयप्रदः मणिनुपुरपादाव्यः त्रिपुरावल्लभेश्वरः बीजहस्तः चक्रनाधो बिन्दुत्रैकोणवासकः पाञ्चभौतिकदेहाङ्गः परमानन्दताण्डवः भुजङ्गभूषणः पञ्चदशाक्षरमनो विश्वेश्वरो विरूपाक्षो विश्वातीतो जगद्गुरुः त्रिचत्वारिंशत्कोणाङ्गः प्रभाचक्रेश्वरप्रभुः नवावरणचक्रेशो नवचक्रेश्वरीप्रियः नाट्येश्वरसभानादः सिंहवर्मप्रपूजितः व्याघ्रचर्माम्बरधरो भीमः ीङ्कारनायकः क्रीङ्काररुद्रश्रीशिवस्तत्त्वातीतो निरञ्जनः रामोऽनन्तस्तत्त्वमूर्तिः रुद्रकालान्तको व्ययः श्रृङ्कार शुम्भुरव्यक्तः त्रिगुणश्चित्प्रकाशकः सौङ्कारसोमस्तत्त्वज्ञो घोरो दक्षाध्वरान्तकः कामारिर्गजसंहर्ता वीरभद्रसदाशिवः भिक्षाटनः कृष्णगन्धप्रियः कङ्कालभैरवः नृसिंहगर्वहरणो ಭದ್ರಕಾ ಮಂತಂತಕ ನಿರ್ವಿಕಲ್ಪೋ ನಿರಾಕಾರೋ ನಿಮ ನಿರಾಮಯ ಬ್ರಹ್ಮ ವಿಷ್ಣು ಪ್ರಿಯ ಆನಂದ್ರೀಮದಭ್ರಸಭಾನ ಶಿವಕಾ ಮನೋಹರ श्रीमदानन्दनटराजस्याष्टोत्तरं शतं नाम्नां सङ्कीर्तयेत् नित्यं सर्वपापप्रणशकं पुत्रपौत्रप्रदं पुत्र वंशवृद्धिदं विषनाशनम् आयुष्करं याधिहरौ सर्वसंपत्प्रदायकं। सर्वमङ्गलसम्प्राप्तिः जायेतस्य हि धुवम् चिदम्बरेश्वरशम्भुः नटेषो नटनप्रियः अपस्मारहरोहंसो नृतराजः सभापतिः पुण्डरीकपुराधीशः श्रीमद्देमसभेश्वरः शिवचिदम्बरमनुर्मन्त्रमूर्तिहरिप्रियः द्वादशान्तस्थितो नृत्तो नृत्तमूर्तिपरात् परानन्दः परं ज्योतिः आनन्दो विभुदेश्वरः परप्रकाशो नृत्ताङ्गो नृत्तपादस्त्रीलोचनः व्याघ्रपादप्रियो मन्त्रः राजस्त्रीवनेश्वरः हरो रत्नसभानादः पतञ्जलिवरप्रदः मन्त्रविग्रह ओङ्कारः शङ्करचन्द्रशेखरः नीलकण्ठो ललाटाक्षो वह्निहस्तो महेश्वरः आनन्दताण्डवः स्वेतो गङ्गाधरो जटाधरः चक्रेशः कुञ्चितपदः भयप्रदः मणिनुपुरपादाव्यः त्रिपुरावल्लभेश्वरः बीजहस्तः चक्रनाथो बिन्दुत्रैकोणवासकः पाञ्चभौतिकदेहाङ्गः परमानन्दताण्डवः भुजङ्गभूषणः पञ्चदशाक्षरमनोहरः हरः विश्वेश्वरो विरूपाक्षो विश्वातीतो जगद्गुरुः त्रिचत्वारिंशत्कोणाङ्गः प्रभाचक्रेश्वरप्रभुः नवावरणचक्रेशो नवचक्रेश्वरीप्रियः नाट्येश्वरसभानादः सिंहवर्मप्रपूजितः व्याघ्रचन्माम्बरधरो भीमः ्रीङ्कारनायकः क्रीङ्काररुद्रश्रीशिवस्तत्त्वातीतो निरञ्जनः रामोऽनन्तस्तत्त्वमूर्तिः रुद्रकालान्तको व्ययः श्रृङ्कार शिम्भुरव्यक्तः त्रिगुणश्चित्प्रकाशकः सौङ्कारसोमस्तत्त्वज्ञो घोरो दक्षाध्वरान्तकः कामारिर्गजसंहर्ता वीरभद्रसदाशिवः भिक्षाटनः कृष्णगन्धप्रियः कङ्कालभैरवः नृसिंहगर्वहरणो भद्रकालीमदान्तकः निर्विकल्पो निराकारो निर्मलाङ्गो निरामयः ब्रह्मविष्णुप्रियः आनन्दनटेशो भक्तवत्सलः श्रीमद्भ्रसभानाथः शिवकामीमनोहरः श्रीमदानन्दनटराजस्याष्टोत्तरं शतं नाम्नां सङ्कीर्तयेत् नित्यं सर्वपापप्रणशकं पुत्रपौत्रप्रदं पुत्र वंशवृद्धिदं विषनाशनम् आयुष्करं याधिहरम् सर्वसंपत्प्रदायकं। सर्वमङ्गलसम्प्राप्तिः जायेतस्य हि धुवम् चिदम्बरेश्वर नटेशो नटनप्रियः अपस्मारहरोहंसो नृतराजः सभापतिः पुण्डरीकपुराधीशः श्रीमद्देमसभेश्वरः मूर्तिहरिप्रियः द्वादशान्तस्थितो नृत्तो नृत्तमूर्तिपरात् परः परानन्दः परं ज्योतिः आनन्दो विभुदेश्वरः परप्रकाशो नृत्ताङ्गो नृत्तपादस्त्रीलोचनः व्याघ्रपादप्रियो मन्त्रः राजस्त्रीवनेश्वरः हरोरत्नसभानाथः पतञ्जलिवरप्रदः मन्त्रविग्रह ओङ्कारः शङ्करचन्द्रशेखरः नीलकण्ठो ललाटाक्षो वह्निहस्तो महेश्वरः आनन्दताण्डवः स्वेतो गङ्गाधरो जटाधरः चक्रेशः कुञ्चितपदः भयप्रदः मणिनुपुरपादाब्जः त्रिपुरावल्लभेश्वरः बीजहस्तः चक्रनाथो बिन्दुत्रैकोणवासकः पाञ्चभौतिकदेहाङ्गः हा। परमानन्दताण्डवः भुजङ्गभूषणः पञ्चदशाक्षरमनोहरः हरः विश्वेश्वरो विरूपाक्षो विश्वातीतो जगद्गुरुः त्रिचत्वारिंशत्कोणाङ्गः प्रभाचक्रेश्वरप्रभुः नवावरणचक्रेशो नवचक्रेश्वरीप्रियः नाट्येश्वरसभानादः सिंहवर्मप्रपूजितः व्याघ्रचन्माम्बरधरो भीमः ीङ्कारनायकः ह्रीङ्काररुद्रश्रीशिवस्तत्त्वातीतो निरञ्जनः रामोऽनन्तस्तत्त्वमूर्तिः रुद्रकालान्तको व्ययः श्रृङ्कार शम्भुरव्यक्तः त्रिगुणश्चित्प्रकाशकः डोङ्कारसोमस्तत्त्वज्ञो घोरो दक्षाध्वरान्तकः कामारिर्गज संहर्ता वीरभद्रसदाशिवः भिक्षाटनः कृष्णगन्धप्रियः कङ्कालभैरवः नृसिंहगर्वहरणो भद्रकालीमदान्तकः निर्विकल्पो निराकारो निर्मलाङ्गो निरामयः ब्रह्मविष्णुप्रियः आनन्दनटेशो भक्तवत्सलः श्रीमद्भ्रसभानाथः शिवकामीमनोहरः श्रीमदानन्दनटराजस्याष्टोत्तरं शतं नाम्नां सङ्कीर्तयेत् नित्यं सर्वपापप्रणशकं पुत्रपौत्रप्रदं पुत्र वंशवृद्धिदं विषनाशनम् आयुष्करं याधिहरम् सर्वसम्पत्प्रदायकं सर्वमङ्गलसम्प्राप्तिः जायेतस्य इति इति-श्रीमदानन्द चतनामस्तोत्रं सम्पूर्णम्